अथ द्वितीयाह्निकम् प्रमाणतर्कसाधनोपालम्भः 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 सिद्धान्ताविरुद्धः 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 पञ्चावयवोपपन्नः सिद्धान्ताविरुद्धः पञ्चावयोपपन्नः सिद्धान्ताविरुद्धः पञ्चावयोपपन्नः सिद्धान्ताविरुद्धः पञ्चावयवोपपन्नः पञ्चावयोपपन्नः पक्षप्रतिपक्षपरिग्रहो वादः पक्षप्रतिपक्षपरिग्रहो वादः पक्षप्रतिपक्षपरिग्रहो वादः पक्षप्रतिपक्षपरिग्रहो वादः प्रमाणतर्कसाधनोपालम्भः सिद्धान्ताविरुद्धः पञ्चावयवोपपन्नः पक्षप्रतिपक्षपरिग्रहो वादः प्रमाणतर्कसाधनोपालम्बः सिद्धान्ताविरुद्धः पञ्चावयोपपन्नः पक्षप्रतिपक्षपरिग्रहो वादः प्रमाणतर्कसाधनोपालम्बः सिद्धान्ताविरुद्धः पञ्चावयोपपन्नः पक्षप्रतिपक्षपरिग्रहो वादः प्रमाणतर्कसाधनोपालम्बः सिद्धान्ताविरुद्धः पञ्चावयोपपन्नः पक्षप्रतिपक्षपरिग्रहो वादः यथोक्तोपपन्नः छलजातिनिग्रहस्थान छलजातिनिग्रहस्थान साधनोपालम्भो जल्पः छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः छलजातिनिग्रहस्थानसाधनोपलम्भो जल्पः यथोक्तपन्नः छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः यथोक्तोपपन्नश्छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः यथोक्तोपपन्नश्छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः यथोक्तोपपन्नः छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः यथोक्तोपपन्नश्छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः यथोक्तोपपन्नश्छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः सप्रतिपक्षस्थापनाहीनो वितण्डा सप्रतिपक्षस्थापनाहीनो वितण्डा सप्रतिपक्षस्थापनाहीनो वितण्डा सप्रतिपक्षस्थापनाहीनो वितण्डा प्रमाणतर्कसाधनोपालम्भः सिद्धान्ताविरुद्धः पञ्चावयवोपपन्नः पक्षप्रतिपक्षपरिग्रहो वादः यथोक्तोपपन्नश्छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः
सप्रतिपक्षस्थापनाहीनो वितण्डा प्रमाणतर्कसाधनोपालम्भः सिद्धान्ताविरुद्धः पञ्चावयोपपन्नः पक्षः प्रतिपक्षो परिग्रहो पक्षप्रतिपक्षपरिग्रहो वादः यथोक्तोपन्नश्छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः सप्रतिपक्षस्थापनाहीनो वितण्डा प्रमाणतर्कसाधनोपालम्भः सिद्धान्तविरुद्धः पञ्चावयवोपपन्नः पक्षप्रतिपक्षः परिग्रहो वादः यथोक्तोपपन्नश्छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः सप्रतिपक्षस्थापनाहीनो वितण्डा सव्यभिचारविरुद्धप्रकरणसमा सव्यभिचारविरुद्धः प्रकरणसमा सव्यभिचारविरुद्धः विरुद्ध प्रकरण उतना ही विरुद्धः विसर्ग कहाँ है सव्यभिचारविरुद्ध प्रकरण समा प्रकरण सम सव्यभिचारविरुद्ध प्रकरण समा सव्यभिचारविरुद्ध प्रकरण समा सव्यभिचारविरुद्ध प्रकरण समा साध्यसमकालातीताः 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 हेत्वाभासाः साध्यसमकालातीता हेत्वाभासाः साध्यसमकालातीता हेत्वाभासाः साध्यसमकालातीता हेत्वाभासाः साध्यसमकालातीता हेत्वाभासाः सव्यभिचारविरुद्धप्रकरणसमसाध्यसमकालातीता हेत्वाभासाः सव्यभिचारविरुद्धप्रकरणसमसाध्यसमकालीता कालातीता हेत्वाभासाः सव्यभिचारविरुद्धप्रकरणसमसाध्यसमकालातीता हेत्वाभासाः सव्यभिचारविरुद्धप्रकरणसमसाध्यसमकालातीता हेत्वाभासाः अनैकान्तिकः सव्यभिचारः अनैकान्तिकः सव्यभिचारः अनैकान्तिकः सव्यभिचारः अनैकान्तिकः सव्यभिचारः सप्रतिपक्षस्थापनाहीनो वितण्डा सव्यभिचारविरुद्धप्रकरणसमसाध्यसमकालातीता हेत्वाभासाः अनैकान्तिकः सव्यभिचारः सप्रतिपक्षस्थापनाहीनो वितण्डा सव्यभिचारविरुद्धप्रकरणसमसाध्यसमकालीता हेत्वाभासाः अनैकान्तिकः सव्यभिचारः सप्रतिपक्षस्थापनाहीनो वितण्डा सव्यभिचारविरुद्धप्रकरणसमसाध्यसमकालातीता हेत्वाभासाः अनैकान्तिकः सव्यभिचारः प्रमाणतर्कसाधनोपालम्भः सिद्धान्ताविरुद्धः पञ्चावयवोपपन्नः पक्षप्रतिपक्षपरिग्रहो वादः यथोक्तोपपन्नश्छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः सप्रतिपक्षस्थापनाहीनो वितण्डा सव्यभिचारविरुद्धप्रकरणसमसाध्यसमकालातीता हेत्वाभासाः अनैकान्तिकः सव्यभिचारः
प्रमाणतर्कसाधनोपालम्भः सिद्धान्ताविरुद्धः पञ्चावयोपपन्नः पक्षप्रतिपक्षः परिग्रहो वादः यथोक्तोपपन्नः छलजाते निग्रहस्थानसाधनोपालम्भो जल्पः सप्रतिपक्षस्थापनाहीनो वितण्डा सव्यभिचारविरुद्धप्रकरणसमसाध्यसमकालातीता हेत्वाभासाः अनेकान्तिकः सव्यभिचारः प्रमाणतर्कसाधनोपालम्भः सिद्धान्तविरुद्धः पञ्चावयोपपन्नः पक्षप्रतिपक्षः परिग्रहो वादः यथोक्तोपपन्नः छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः सप्रतिपक्षस्थापनाहीनो वितण्डा सव्यभिचारविरुद्धप्रकरणसमसाध्यसमकालातीता हेत्वाभासाः अनेकान्तिकः सव्यभिचारः प्रमाणतर्कसाधनोपालम्भः सिद्धान्तविरुद्धः पञ्चावयोपपन्नः पक्षः प्रतिपक्षो परिग्रहो वादः यथोक्तोपपन्नः छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः सप्रतिपक्षस्थापनाहीनो वितण्डा सव्यभिचारविरुद्धप्रकरणसमसाध्यसमकालातीता हेत्वाभासाः अनेकान्तिकः सव्यभिचारः सिद्धान्तमभ्युपेत्य सिद्धान्तमभ्युपेत्य तद्विरोधी विरुद्धः सिद्धान्तमभ्युपेत्य तद्विरोधी विरुद्धः सिद्धान्तमभ्युपेत्य तद्विरोधी विरुद्धः सिद्धान्तमभ्युपेत्य तद्विरोधी विरुद्धः यस्मात् प्रकरणचिन्ता यस्मात् प्रकरणचिन्ता यस्मात् प्रकरणचिन्ता यस्मात् प्रकरणचिन्ता सनिर्णयार्थमपदिष्टः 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 प्रकरणसमः सनिर्णयार्थमपदिष्टः प्रकरणसमः सनिर्णयार्थमपदिष्टः प्रकरणसमः सनिर्णयार्थमपदिष्टः प्रकरणसमः यस्मात् प्रकरणचिन्ता सनिर्णयार्थमपदिष्टः प्रकरणसमः यस्मात् प्रकरणचिन्ता सनिर्णयार्थमपदिष्टः प्रकरणसमः यस्मात् प्रकरणचिन्ता सनिर्णयार्थमपदिष्टः प्रकरणसमः साध्याविशिष्टः साध्यत्वात् साध्यसमः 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 कालात्ययापदिष्टः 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 कालातीतः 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 कालात्ययापदिष्टः कालातीतः कालात्ययापदिष्टः कालातीतः कालात्ययापदिष्टः कालातीतः यस
वचनविघातः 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 अर्थविकल्पोपपत्याच्छलम् अर्थविकल्पोपत्याच्छलम् अर्थविकल्पोपपत्याच्छलम् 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 वचनविघातोऽर्थविकल्पोपपत्याच्छलम् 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 कालात्यया साध्याविशिष्टः साध्यत्वात् साध्यसमः कालात्ययापदिष्टः कालातीतः वचनविघातोऽर्थविकल्पोपपत्याच्छलम् साध्यविशिष्टः साध्यत्वात् साध्यसमः कालात्ययापदिष्टः कालातीतः वचनविघातोऽर्थविकल्पोपपत्याच्छलम् साध्यविशिष्टः साध्यत्वात् साध्यसमः कालात्ययापदिष्टः कालातीतः वचनविघातोऽर्थविकल्पोपपत्याच्छलम् साध्यविशिष्टः साध्यत्वात् साध्यसमः कालात्ययापदिष्टः कालातीतः वचनविघातोऽर्थविकल्पोपपत्याच्छलम् तत्त्रिविधम्। ये पूरा बोला ना? आराम से नहीं। सिद्धान्तमभ्युपेत्य तद्विरोधी विरुद्धः यस्मात् प्रकरणचिन्तासनिर्णयार्थमपदिष्टः प्रकरणसमः कालात्ययापदिष्टः कालातीतः वचनविघातोऽर्थविकल्पोपपत्याच्छलम् सिद्धान्तमभ्युपेत्य तद्विरोधी विरुद्धः तद्विरोधी विरुद्धः सिद्धान्तमभ्युपेत्य तद्विरोधी विरुद्धः विरोधी दीर्घ है। सिद्धान्तमभ्युपेत्य तद्विरोधी विरुद्धः यस्मात् प्रकरणचिन्तासनिर्णयार्थमपदिष्टः प्रकरणसमः साध्याविशिष्टः साध्यत्वात् साध्यसमः कालात्ययापदिष्टः कालातीतः वचनविघातोऽर्थविकल्पोपपत्याच्छलम् सिद्धान्तमभ्युपेत्य तद्विरोधी विरुद्धः यस्मात् प्रकरणचिन्तासनिर्णयार्थमपदिष्टः प्रकरणसमः साध्यविशिष्टः साध्यत्वात् साध्यसमः साध्याविशिष्टः साध्याविशिष्टः साध्यत्वात् साध्यसमः कालात्ययापदिष्टः कालातीतः वचनविघातोऽर्थविकल्प प्रमाण तर्कसाधनोपालम्भः प्रमाणतर्कसाधनोपालम्बः सिद्धान्ताविरुद्धः पञ्चावयोपपन्नः पक्षप्रतिपक्षपरिग्रहो वादः यथोक्तोपपन्नच्छलजातिनिग्रहस्थानसाधनोपालम्भो जल्पः सप्रतिपक्षस्थापनाहीनो वितण्डा सव्यभिचारविरुद्धप्रकरणसमसाध्यसमकालातीता हेत्वाभासः हेत्वाभासाः अनेकान्तिकः सव्यभिचारः सिद्धान्तमभ्युपेत्य तद्विरोधी विरुद्धः यस्मात् प्रकरणचिन्तासनिर्णयार्थमपदिष्टः प्रकरणसमः साध्याविशिष्टः साध्यत्वात् साध्यसमः कालात्ययापदिष्टः कालातीतः वचनविघातोऽर्थविकल्पोपपत्याच्छलम् तत्त्रिविधम्
वाक्छलं सामान्यच्छलमुपचारच्छलं चेति तत्त्रिविधं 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 वाक्छलं सामान्यच्छलमुपचारच्छलं चेति उपचारच्छलं चेति डबल चाय ना उपचारच्छलं चेति अविशेषाभिहितेऽर्थे अविशेषाभिहितेऽर्थे वक्तुरभिप्रायात् वक्तुरभिप्रायात् अर्थान्तरकल्पनावाक्छलम् अर्थान्तरकल्पनावाक्छलम् अविशेषाभिहितेऽर्थे वक्तुरभिप्रायादर्थान्तरकल्पना वाक्छलम् अविशेषाभिहितेऽर्थे वक्तुरभिप्रायादर्थान्तरकल्पनावाक्छलम् अविशेषाभिहितेऽर्थे वक्तुरभिप्रायादर्थान्तरकल्पनावाक्छलम् अविशेषाभिहितेऽर्थे वक्तुरभिप्रायदर्थान्तरकल्पनावाक्छलम् संभवतोऽर्थस्य अतिसामान्ययोगात् असम्भूतार्थकल्पना वाक्सामान्यच्छलम् असम्भूतार्थकल्पना सामान्यच्छलम् असम्भूतार्थकल्पना सामान्यच्छलम् असम्भूतार्थकल्पना सामान्यच्छलम् संभवतोऽर्थस्यातिसामान्ययोगादसम्भूतार्थकल्पना सामान्यच्छलम् संभवतोऽर्थस्यातिसामान्ययोगादसम्भूतार्थकल्पना सामान्यच्छलम् संभवतोऽर्थस्यातिसामान्ययोगादसम्भूतार्थकल्पना सामान्यच्छलम् संभवतोऽर्थस्यातिसामान्ययोगादसम्भूतार्थकल्पना सामान्यच्छलम् संभवतोऽर्थस्यातिसामान्ययोगादसम्भूतार्थकल्पनाच्छलम् तत्त्रिविधं वाक्छलं सामान्यच्छलमुपचारच्छलं चेति अविशेषाभिहितेऽर्थे वक्तुरभिप्रायादर्थान्तरकल्पनावाक्छलम्
संभवतोऽर्थस्याति सामान्योगात् सामान्ययोगात् असम्भूतार्थकल्पना सामान्यच्छलम् धर्मविकल्पनिर्देशे अर्थसद्भावात् अर्थसद्भावप्रतिषेधः धर्मविकल्पनिर्देशे अर्थसद्भावप्रतिषेधः उपचारच्छलम् धर्मविकल्पनिर्देशे अर्थसद्भावप्रतिषेध उपचारच्छलम् धर्मविकल्पनिर्देशे अर्थसद्भावप्रतिषेध उपचारच्छलम् धर्मविकल्पनिर्देशे अर्थसद्भावप्रतिषेध उपचारच्छलम् वाक्छलमेवोपचारच्छलम् तदविशेषात् वाक्छलमेवोपचारच्छलं तदविशेषात् वाक्छलमेवोपचारच्छलं तद्विशेषात् संभवतोऽर्थस्याति सामान्ययोगादसम्भूतार्थकल्पना सामान्यच्छलम् धर्मविकल्पनिर्देशेऽर्थसद्भावप्रतिषेध उपचारच्छलम् वाक्छलमेवोपचारच्छलं तदविशेषात् संभवतोऽर्थस्याति सामान्ययोगादसम्भूतार्थकल्पना सामान्यच्छलम् धर्मविकल्पे विकल्पनिर्देशे अर्थसद्भावप्रतिषेध उपचारच्छलम् वाक्छलमेवोपचारच्छलं तद्विशेषात् न तदर्थान्तरभावात् संभवतोऽर्थस्याति देखो एक बार संभवतोऽर्थस्याति सामान्ययोगादसम्भूतार्थकल्पना सामान्यच्छलम् धर्मविकल्पनिर्देशेऽर्थसद्भावप्रतिषेध उपचारच्छलम् वाक्छलमेवोपचारच्छलं तदविशेषात् न तदर्थान्तरभावात् संभवतोऽर्थस्याति सामान्ययोगादसम्भूतार्थकल्पना सामान्यच्छलम् धर्मविकल्पनिर्देशेऽर्थसद्भावप्रतिषेध उपचारच्छलम् वाक्छलमेवोपचारच्छलं तद्विशेषात् न तदर्थान्तरभावात् तत्त्रिविधं वाक्छलं सामान्यच्छलमुपचारच्छलं चेति
अविशेषाभिहित इतेऽर्थे वक्तुरभिप्रायदर्शनादर्थान्तरकल्पना वाक्छलम् सम्भवतोऽर्थस्याति सामान्ययोगादसम्भूतार्थकल्पना सामान्यच्छलम् धर्मविकल्पनिर्देशेऽर्थसद्भावप्रतिषेध उपचारच्छलम् वाक्छलमेवोपचारच्छलं तद्विशेषात् न तदर्थान्तरभावात् तत्त्रिविधं वाक्छलं सामान्यच्छलमुपचारच्छलं चेति अविशेषाभिहितर्थे वक्तुरभिप्रायदर्थान्तरकल्पना वाक्छलं सम्भवतोऽर्थस्याति सामान्ययोगादसम्भूतार्थकल्पना सामान्यच्छलं सद्भावप्रतिषेध उपचारच्छलं वाक्छलमेवोपचारच्छलं तद्विशेषात् न तदर्थान्तरभावात् अविशेषे वा किञ्चित् साधर्म्यात् अविशेषे वा किञ्चित् साधर्म्यात् अविशेषे वा किञ्चित् साधर्म्यात् एकच्छलप्रसङ्गः अविशेषे वा किञ्चित् साधर्म्यादेकच्छलप्रसङ्गः अविशेषे वा किञ्चित् साधर्म्यादेकच्छलप्रसङ्गः अविशेषे वा किञ्चित् साधर्म्यादेकच्छलप्रसङ्गः साधर्म्यवैधर्म्याभ्यां प्रत्यवस्थानं जातिः साधर्म्यवैधर्म्याभ्यां प्रत्यवस्थानं जातिः साधर्मवैधर्म्याभ्यां प्रत्यवस्थानं जातिः साधर्मवैधर्म्याभ्यां प्रत्यवस्थानं जातिः विप्रतिपत्तिरप्रतिपत्तिः विप्रतिपत्तिरप्रतिपत्तिश्च विप्रतिपत्तिरप्रतिपत्तिः विप्रतिपत्तिरप्रतिपत्तिः विप्रतिपत्तिरप्रतिपत्तिश्च निग्रहस्थानम् विप्रतिपत्तिरप्रतिपत्तिश्च विग्रहस्थानं विप्रतिपत्तिरप्रतिपत्तिश्च विग्रहस्थानं विप्रतिपत्तिरप्रतिपत्तिश्च विनिग्रहस्थानम् तद्विकल्पात् जातिनिग्रहस्थानबहुत्वम् साधर्म्यवैधर्म्याभ्यां प्रत्यवस्थानं जातिः विप्रतिपत्त्यः न तदर्थान्तरभावात् अविशेषे वा किञ्चित् साधर्म्यादेकच्छलप्रसङ्गः साधर्म्यवैधर्म्याभ्यां प्रत्यवस्थानं जातिः विप्रतिपत्तिरप्रतिपत्तिश्च निग्रहस्थानम् तद्विकल्पात् जातिनिग्रहस्थानबहुत्वम् इति
न इति द्वितीयः खण्डः द्वितीयोऽङ्कम् न तदर्थान्तरभावात् अविशेषे वा किञ्चित् साधर्म्यादेकछलप्रसङ्गः साधर्म्यवैधर्म्याभ्यां प्रत्यवस्थानं जातिः विप्रतिपत्तिरप्रतिपत्तिश्च निग्रहस्थानं तद्विकल्पाज्जातिनिग्रहस्थानबहुत्वं न तदर्थान्तर्भावात् अविशेषे वा किञ्चित् साधर्म्यादेकछलप्रसङ्गः साधर्म्यवैधर्म्याभ्यां प्रत्यवस्थानं जातिः विप्रतिपत्तिरप्रतिपत्तिश्च निग्रहस्थानं तद्विकल्पाज्जातिनिग्रहस्थानबहुत्वं न तदर्थान्तर्भावात् अविशेषे वा किञ्चित् साधर्म्यादेकछलप्रसङ्गः साधर्म्यवैधर्म्याभ्यां प्रत्यवस्थानं जातिः विप्रतिपत्तिरप्रतिपत्तिश्च निग्रहस्थानं तत्त्रिविधं वाक्छलं सामान्यछलमुपचारछलं चेति अविशेषाभिहितेऽर्थे वक्तुरभिप्रायदर्थान्तरकल्पनावाक्छलम् सम्भवतोऽर्थस्यातिसामान्ययोगादसम्भूतार्थकल्पना सामान्यच्छलं धर्मविकल्पनिर्देशेऽर्थसद्भावप्रतिषेध उपचारच्छलं वाक्छलमेवोपचारच्छलं तद्विशेषात् न तदर्थान्तरभावात् अविशेषे वा किञ्चित् साधर्म्यादेकछलप्रसङ्गः साधर्म्यवैधर्म्याभ्यां प्रत्यवस्थानं जातिः विप्रतिपत्तिरप्रतिपत्तिश्च निग्रहस्थानं तद्विकल्पाज्जातिनिग्रहस्थानबहुत्वम् इति प्रथमाध्यायस्य द्वितीयाह्निकम् अस्मद्गुरुपरम्परायै नमो नमः। एक बार पूरा बोल दीजिए। प्रमाणतर्कसाधनोपालम्भः सिद्धान्ताविरुद्धः पञ्चावयवोपपन्नः पक्षप्रतिपक्षपरिग्रहो वादः यथोक्तोपपन्नश्छलजातिनिग्रहस्थानानां गुणे सभे निग्रहस्थानानां छलजातिनिग्रहस्थान निग्रहस्थान साधनोपालम्भो जल्पः सप्रतिपक्षस्थापनाहीनो विदण्डा बोलो सव्यभिचार विरुद्ध प्रकरण समसाध्यता हेत्वा भासाः अनेकान्तिकः सव्यभिचारः सिद्धान्तमभ्युपेत्य तद्विरोधी विरुद्धः यस्मात् प्रकरणचिन्ता सनिर्णयार्थमुपदिष्टः प्रकरणसमः साध्या विशिष्टः साध्यत्वात् साध्यसमः कालात्ययापदिष्टः कालातीतः वचनविघातार्थविकल्पोपपत्याच्छलम् तत्त्रिविधं वाक्छलं सामान्यछलमुपचारछलं चेति अविशेषाभिहितेऽर्थे वक्तुरभिप्रायार्थान्तरकल्पना वाक्छलं सम्भवतर्थस्यातिसामान्ययोगार्थसम्भूतार्थकल्पना सामान्यच्छलं धर्मविकल्पनिर्देशे अर्थसद्भावप्रतिषेधोपचारच्छलं वाक्छलमेवोपचारच्छलं तद्विशेषात् न तदर्थान्तरभावात् अविशेषे वा किञ्चित् साधर्म्यात् एकछलप्रसङ्गः साधर्म्यवैधर्म्याभ्यां प्रत्यवस्थानं जातिः विप्रतिपत्तिरप्रतिपत्तिश्च निग्रहस्थानं तद्विकल्पात् जातिनिग्रहस्थानं बहुत्वम्
इति द्वितीयाह्निकम्। ॐ